अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च
गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते।
पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं
देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते
अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च गृहाणार्थं नमोऽस्तु ते अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते पुत्रां पौत्रांश्च सौख्यं च
गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। अवैधव्यं च सौभाग्यं देहि त्वं मम सुव्रते। पुत्रां पौत्रांश्च सौख्यं च गृहाणार्धं नमोऽस्तु ते। आपल्याला व्हिडिओ आवडला असल्यास लाईक करा। असेच नवनवीन व्हिडिओ पाहण्यासाठी चॅनलला सबस्क्राईब करा व व्हिडिओ कसा वाटला हे कमेंट करून नक्की सांगा।